श्रीगणेशाय नमः। ॐ ध्यायत्कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननाम्। ॐ नीलोत्पलदलप्रख्यां शत्रुसङ्घविदारिणीं नरमुण्डौ तथा खड्गं कमलं वरदं तथा। ॐ बिभ्राणां रक्तवदनां द्रष्टालिं घोररूपिणीम् अट्टाट्टहासनिरतां सर्वदा च दिगम्बराम्। ॐ शवासनस्थितां देवीं मुण्डमाला विभूषिताम् इति ध्यात्वा महादेवीं ततस्तु हृदयं पठेत्। ॐ कालिका घोररूपाढ्या सर्वकामफलप्रदा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ॐ ह्रीं ह्रीं स्वरूपिणीं श्रेष्ठा त्रिषु लोकेषु दुर्लभा तव स्नेहान् मया ख्यातं न देयं यस्य कस्यचित्। ॐ अथ ध्यानं प्रवक्ष्यामि निशामय परात्मिके यस्य विज्ञानमात्रेण जीवन्मुक्तो भविष्यति। ॐ नागयज्ञोपवीताञ्च चन्द्रार्धकृतशेखरां जटाजुटाञ्च संचित्य महाकालसमीपगान्।